हरिः ओम्। सुप्रभातं, नमांसि। स्वस्ति सर्वेभ्यः। 26.2। अब्दे मार्च् मासस्य 18 दिनाङ्कः, कलियुगाब्दः 1127। श्रीविश्वावसु नाम संवत्सरः, उत्तरायणं, शिशिर ऋतुः, फाल्गुनः मासः, सौरमानरीत्या मीनमासस्य चतुर्थं दिनं, कृष्णपक्षः, तिथिः चतुर्दशी, तदुपरि अमावस्या, वासरः सौम्यवासरः, नक्षत्रं पूर्वभाद्रपदा, योगः शुभः, करणं शकुनिः, तदुपरि चतुष्पात्। कालस्वरूपस्य भगवतो नारायणस्य परमानुग्रहेण सर्वेषाम् उद्दिष्टकार्यसिद्धिर्भवतु। सर्वेषाम् आयुरारोग्यसौख्यमस्तु। आरब्धकर्माणि शुभपर्यवसायीनि भवन्तु। सत्सङ्गप्राप्तिरस्तु। सर्वे देशसेवासन्नद्धाः, दीनानुकम्पायुक्ताः, दानशीलाः, धार्मिकाश्च सन्तु। शुभदिनम् इति गीर्वाणी।